भगवत गीता चैप्टर 3 अत तृतीयोऽध्यायः चैप्टर 3 वर्स 1 अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव चैप्टर 3 वर्स 2 व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् चैप्टर 3 वर्स 3 श्री भगवान उवाच लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां चैप्टर 3 वर्स 4 न कर्मणाम नारंभार नैष्कर्म्यं पुरुषोष्णुते न च संन्यसनादेव सिद्धिं समधिगच्छति चैप्टर 3 वर्स 5 न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः चैप्टर 3 वर्स 6 कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते चैप्टर 3 वर्स 7 यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः सविशिष्यते चैप्टर 3 वर्स 8 नियतं कुरु कर्म त्वं कर्म ज्यायो ह्य कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः चैप्टर 3 वर्स 9 यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर चैप्टर 3 वर्स 10 सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक् Chapter 3, verse 11. Devan bhavayatanena, te deva bhavayantu vaha, parasparam bhavayantaha, shreya paramavapsyataha. Chapter 3, verse 12. Ishthan bhogan hi vo deva, dasyante yajna bhavitaha, तैर्दत्तान प्रदायेभ्यो यो भुङ्क्ते स्तेन एव सः चैप्टर 3 वर्स 13 यज्ञशिष्ठाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात् चैप्टर 3 वर्स 14 अन्नाद् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः चैप्टर 3 वर्स 15 कर्म ब्राह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् Chapter 3, verse 16. Evam pravartitam chakram nanuvartayati hayaha aghayur indriya ramo mogham partha sajivati. Chapter 3, verse 17. Yastvatma ratireva syad atma triptascha manavaha atmanyeva cha santushtas तस्य कार्यं न विद्यते चैप्टर 3 वर्स 18
नैव तस्य कृते नार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्तव्यपाश्रयः। चैप्टर 3 वर्स 19। तस्मादसक्त सततम् कार्यं कर्म समाचर असक्तो ह्याचरण कर्म परम आपनोति पुरुष। कर्मणैव हि संसिद्धिम् आसिता जनकादयः लोकसंग्रहमेवापि संपश्यन् कर्तुमर्हसि। चैप्टर 3 वर्स 21। यद्यत् आचरति श्रेष्ठ तत्तद् एवेतरो जनः स यत् प्रमाणां कुरुते लोकस्तद् अनुवर्तते। चैप्टर 3 वर्स 22। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि। चैप्टर 3 वर्स 23। यदि ह्यहं न वर्तेयं जातु कर्मण्यतान्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। चैप्टर 3 वर्स 24। उत्सीदैरिमे लोका न कुर्यां कर्म छेदहम् संकरस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः। चैप्टर 3 वर्स 25। सक्ताः कर्मण्य विद्वांसो यता कुर्वन्ति भारत कुर्याद् विद्वांस्तता सत्तश चिकीर्षुर्लोकसंग्रहम्। चैप्टर 3 वर्स 26। न बुद्धि भेदं जनयेत् अज्ञानां कर्मसंगिनां जोषयेत् सर्वकर्माणि विद्वान्युक्तः समाचरन्। चैप्टर 3 वर्स 27। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते। चैप्टर 3 वर्स 28। तत्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। चैप्टर 3 वर्स 29। प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। चैप्टर 3 वर्स 30। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। चैप्टर 3 वर्स 31। ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। चैप्टर 3 वर्स 32। एत्वे तद् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञान विमूढांस्तान् विद्धि नष्ठान चेतसः। चैप्टर 3 वर्स 33। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। चैप्टर 3 वर्स 34। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्तिनौ। चैप्टर 3 वर्स 35।
श्रेयान् स्वधर्म विगुणः परधर्मात् स्वनष्टितात् स्वधर्मे निधनं श्रेयः परधर्मो भयापहः. Chapter 3, verse 36. Arjuna uvacha atha kena prayuktoyam papam charati purushah anichannapi varshneya baladeva niyojitah. Chapter 3, verse 37. Shri Bhagavan uvacha kama esha krodha esha rajoguna samudbhavaha mahashano mahapapma vidhyenam ihavairinam. Chapter 3, verse 38. Dhumena vriyate vahner yatha darsho malena cha yatolbena vrito garbhas tata tene damavritam. Chapter 3, verse 39. Avritam jnanametena jnanino nityavairina kamarupena kaunteya dushpurena nalena cha. Chapter 3, verse 40. Indriyani mano buddhir asyadhishtana muchate etair vimohayatyesha jnanam mavritya dehinam. Chapter 3, verse 41. Tasmatvam indriyanyado niyamya bharatarshabha papmanam prajahihenam jnana vijnana nashanam. Chapter 3, verse 42. Indriyani paranyahur indriyebhya param manaha manasastu para buddhir yo buddhe paratastu saha. Finally, chapter 3, verse 43. Evam buddhe param buddhva samstabhyatmanamatmana jahi shatrum mahabaho kamarupam durasadam.